आयुधादीनां वासना ह्य अस्माभिरधीतम् अद्य सर्वानन्दमयीं मध्ये महात्रिपुरसुन्दरीं यजामति रहस्यां तां महार्चिः स्पन्दधर्मिणीं। सर्वानंदमयीम अर्थात सर्वानंदमये चक्रे बिंदु चक्रे महात्रिपुर सुंदरीम अतिरहस्यां महर्षि तत् अष्टारे भवति रहस्यम रहस्य अतिरहस्य परात् परातिरहस्य। तो सर्वानंदमयी चक्रे यजाम अतिरहस्यां तां महर्षि स्पंदधर्मिणीं महर्षि वह्निसदृशं तस्य स्पंदधर्मिणीं भगवतीं यजामि विवृशामि महाहंतां संवित् स्रोतो महानदीं। संवित् स्रोतात् निस्सरतीं महानदीं महाहंता रूपिणीं महानदीं विवृशामि। जनिपालन धर्मेण जपेनंतर मुखात्मता। जनिपालन जपानाव जकारः भवति जने उत्पत्त्यादि हेतुत्वात् और मकारः भवति पकारः भवति पालनम्। तो यः सृष्ट्वा पालयति तस्य नाम यत् सृष्ट्वा पाल्यते तस्य नाम जप। यद्वा यथा सृष्ट्वा जगतीं सृष्ट्वा पाल्यते तस्य नाम जप। यस्य नैर्गतिको अर्थः अत्र लिखितम्। जनिपालधर्मत्वात् जपेन अंतर्मुखात्मना। अंतर्मुखतया सृष्टिः स्थितिः इत्यादि हेतुत्वम् एव भवति जपः। संवितमये महावगनो विमर्श परमार्चिषि श्रद्धि करोमि अक्षवृत्ति तिलाज्याहुति कर्मणा। तिलादि आहुति कर्मणा श्रद्धि करोमि हो अहम संवितमये विमर्श परमार्चिषि विमर्श महावग्नौ अक्षवृत्तिं जुहोम्यहम्। सुषुम्ना वर्तमना नित्यम् अक्षवृत्तिं जुहोम्यहम् इति अस्मिन् अभिप्रेतम्। सर्वज्ञत्वादि शक्तीनां समितिरूप विमर्शनम विलयांग विधानेन विदधामि विधानत्। तत्र विलयांगः किं सर्वज्ञस्य ब्रह्मणः नित्यतृप्तिधाम्नि विष्णु विष्णु विष्णवी विष्णु विष्णवी विष्णोः विष्णवी विलापनम विष्णोः नित्यमलु शक्तिधाम्नि रुद्रे विलापनम रुद्रस्य ईश्वरे विलापनम ईश्वरस्य सदाशिवे विलापनम। विलयांग विधानेन विदधामि विधानतः विश्वभेद प्रलय प्रायां महासंवित्तजां भावयामि महाकावं कलाध्यानेन। यदा पूजा अर्चनादौ अंतर्यागः भवति अंतर्यागानन्तरं भवति कामकलाध्यानं भावयामि। कामकलाध्यानं भवति विश्वभेद प्रलय प्रायां महासंवित निजाम भावयामि। कामकलाध्यानेन नित्यता महासंवित निजाम महासंवित तत्र उक्तम् एवं नित्यम् अहर्निशम् आत्मानं कामकलात्मकं ध्यायेत। पराबीजं हृदयात्मकेन हृदयात्मत्वेन ध्यात्वा नित्यशः आत्मानं कामकलात्मकं ध्यायेत इति कामकलाया ध्यानं। तत्र कामकलाया ध्यानं सदैव क्रियते, किन्तु पूजायाः अनन्तरं तत्र यथोक्तविधानेन यथा सम्प्रदायः कामकला ध्यानं भवति। सौभाग्य हृद्विमर्शेन संवित सर्वात्मभावनां तन्मयत्वफलावाप्त्यै करोम्यहम् अनारतम्। सौभाग्य हृद्विमर्शः संवित सर्वात्मभावनं भवति शक्तिबीजेन और कामकलात्मकं स्वात्मानं भावयेत्। तन्मयत्वफलावाप्त्यै करोम्यहम् अनारतम्। तन्मयत्व अस्य फलं किं? तन्मयत्वम्। इत्थं कामकलात्मकां भगवतीम् अन्तःसमाराधयन् आनन्दाम्बुधिमज्जनं प्रणवधाम् आनन्दथुं सज्जन। ये आनन्दथुं यद्भवति तत्प्राप्त्यर्थं तद्भवति तन्मयत्वात्।
तन्मयत्वमेव तावत् तस्य कामकलायाः स्वात्मभेदेन विमर्शः पराबीजस्य तद् हृदयत्वेन ध्यानस्य फलम्। अर्चास्थानानि मानिन्यै देवतायै चिदात्मने ददामि च बलिव्याजात् विकल्पाद् विकल्प विघ्न शब्दितान्। अर्चायाः कामकलाध्यानानन्तरं किं भवति? बलिदानं। तद् बलिदानं भवति अर्चास्थानानि मानिन्यै तत्र अर्चास्थाने देवताः सन्ति, स्थानिनि तत्र स्थानिन्युपक्रमणं भवति, स्थानदेवताः सन्ति, तासां कृते चिदात्मने मानिन्यै देवतायै बलिव्याजात्। बलिः यत् क्रियते सर्वं कृत्वा सर्वभूतेभ्यो ओं फट् स्वाहा इति मन्त्रेण बलिदानं क्रियते। तत्र बलिः भवति विकल्पात् विकल्प विघ्न शब्दितान्। विघ्नानाम् एव तस्मिन् बलिदानं भवति। अर्थात् विघ्नान् अपि यथा भगवती संविदात्मिका भगवती षट्त्रिंशत् तत्त्वान् व्याप्नोति, यद्वा मायोपरि तत्त्वान् व्याप्नोति, तथैव भेद्य तथा जनकत्वेन विघ्नान् अपि व्याप्नोति। तत्र विघ्नानां विकल्पानां तत्र विकल्पा एव विघ्नाः भवन्ति। अर्थात् प्रत्यभिज्ञाहृदयरीत्या विकल्पसंस्कारः, यद्वा विकल्पक्षयः, विकल्पानां क्षय एव अत्र बलिदानं। कायवाङ् मनसेयं शिवैकात्म्येन योजना नमस्कृतिं करोमि तां संविदरूपविमर्शिनी। बलिदाने कृते सति तदनन्तरं नमस्कारः अत्र किं? कायवाङ् मनसा इयं शिवात्मैक्य शरीरेण मनसा वचसा शिवात्मैक्य योजना, शिवेन ऐक्यं कामेश्वरः प्रकाशात्मा। किमर्थ अस्य सम्पूर्णं पूर्वार्धं किं वर्तते? कामेश्वरः प्रकाशात्मा श्रीतिशस्तत्र देवता, श्रीतस्तत्र देवता ज्ञात्वेदं गुरुवक्त्राब्जात् कृता पूजा महाफल। तत्र कामेश्वरी भवति श्री तु इतस्तत्र श्रीतिशस्तत्र देवता, श्री देवता भगवती तत्र देवी वर्तते, तम पदार्थस्य वाच्यार्थभूता और तत्पदार्थस्य भवति वाच्यार्थभूता। यद्वा वाच्यार्थः प्रकाशरूपः कामेश्वर, उभयोः ऐक्यं भवति प्रणामाः नमस्कृतिम्। अग्रे अस्मिन् न आसीत्, किन्तु पञ्चाक्षरभाष्यम् अद्य अवलोकयिष्यामः। पञ्चाक्षरभाष्ये नमः इति नवे रचि नमः नमयि इति नमस्कारः। मयि चैत्यं वैद्यं वा मयि स्वसंविदाकारे न वर्तते इत्यपि नमस्कारस्य अर्थान्तरः अस्मिन् दीयते। पद्मपादाचार्य नमस्कृतिं करोमि तां संविदरूपा विमर्शिनीम् इदन्तोल्लासितं हव्यं संविच्चक्रस्य मध्यगं महाहन्ती करोम्येवं तदिदं च विमृश्यते। तदनन्तरं विमर्शनाम इदन्तायाः इदन्तारूपहव्यम् इदन्तारूपेण उल्लसितं हव्यं संविच्चक्रस्य मध्यगं। संविच्चक्रे यत् पूर्णाहन्तायाः पराहन्तायाः स्फारभूतः संवित् स्वसंवित् चक्रं तस्य स्वसंवित् देवता चक्रिं स्वसंवित् प्रतिविज्ञाहृदये स्वसंवित् देवता चक्रं यद् पदम् आगच्छति अन्तिमे सूत्रे, तत्रैव स्वसंवित् देवता चक्रेश्वरत्वं भवति। स्वसंवित् देवता चक्रस्य ऐश्वर्यं तर्हि एव भवति यदि इदन्तास्पदस्य इदङ्कारास्पदस्य प्रतियोगिनः तत्र अहमि आसमन्तात् प्रलयः स्यात्। इदन्तायाः उल्लसितायाः इदन्तायाः एवं विच्छेदः शिष्टतरः भविष्यति। इदन्तोल्लासितं हव्यं संवित् चक्रस्य मध्यगं महाहन्ती करोति। एकस्तु अहन्ता भवति अहमिदम् इति तारतम्येन। तत् कथं भवति?
इदमहं भवति शुद्धविद्यायाम्, अहम् इदं भवति ईश्वरदशायां, सदाशिवदशायाम् अहम् इति भवति, शक्ति शिवदशायाम् अहमहम् इति भवति। तो तत् अहमहं भवति महाहन्तिकारः। यस्मिन् इदन्तायाः लेशमात्रमपि न भवति तद् भवन्ति महा अहन्ता। तो तस्मिन्नहं तस्य विमर्शपूर्वकम् अहं समितचक्रे संविदधनौ होमं करोमि यद्वा प्रविलापनम्। अत्र प्रविलापनम् एव तावत् प्रसङ्गः। होमस्तु पुरा जातम् अग्रेपि वक्ष्यति। तो मन्ये उपरि यत् होमः प्रोक्तं तत् अन्तर्यागे यत् हूयते, पुण्यं जुहोमि, पापं जुहोमि, विकल्पं जुहोमि, सङ्कल्पं जुहोमि इति लक्षणः होमः उपरि प्रोक्तम्। अत्र होमः पूजाङ्गत्वेन, श्रीविद्याङ्गत्वेन, श्रीचक्रार्चनाङ्गत्वेन ईशानुकोणे वेद्ये इत्यादिकं निर्माय तस्मिन् स्ववेदशाखोक्तरीत्या कन्यादानं तत्र संस्कारादिकं कृत्वा भूसंस्कारवेद्याः तदनन्तरम् अग्निमाधाय तत् यः होमः क्रियते तस्यैव अत्र प्रसङ्गः। महाहन्ति संविदग्नौ महासारे विमर्शैकशरीरिणि भेदाभासमिदम् अप्यं जुहोम्य पुनरुद्भवम्। महासारभूते संविदग्नौ विमर्शैक प्रत्यवमर्शरूपिणी या अग्निः विमर्शाग्निः, तस्मिन् भेदाभास इदं भेदाभासम् हव्यं जुहोमि अपुनरुद्भवम्। भेदाभास भिन्नवेति प्रतात्वं यत् मायीयं मलं भवति, तत् मायीयं मलं तस्य च कार्यं सकार्यं मायीयं मलम् अहम् अपुनरुद्भवम् अस्मिन् संविदग्नौ जुहोमि। तेन किम् अपुनरुद्भवम्, पुनः तस्य उन्मीलनं न भवति। क्रियाशेषमशेषेण विमृशामि चिदात्मकम्, परामर्शः परा पूजा पवित्रं हि विधीयते। तो एवं एतावता परापूजायाः निरूपणं जातं। तो सर्वान्ते यदस्माभिः भगवत्याः कृते समर्प्यते परया अपरया परापर्यया सपर्यया सर्वोपचारैः सम्पूजिता सन्तर्पिता सन्तुष्टास्तु इति। तत्र किं परापूजा किम् एतावता षट्षष्टिश्लोकीभ्यः परापूजायाः निरूपणं जातम्। अस्मिन् प्रायशः वासना एव भवति, अर्थात् उपचाराणाम् अत्र गौणं भवति। उपचाराणां पारमार्थिकम् अर्थं मनसि निधाय यत् क्रियते तद्भवति। वासना अर्थ प्रायशः शिवयोः ऐक्यविभावनम् एव तत्र वासना। तस्मिन् यत्किमपि पर्यवसीयते तत्सर्वं वासना इति पदेन निर्दिश्यते। भावना इत्यस्य आगमिका पर्यायः वासना भवति। यथा मीमांसकानां मते भावना क्रियते, भावना भवति, तदैव अत्र वासना भवति। क्रमवासना शुभा विरुद्धहीनं क्रममार्गशोधिनीं हिताहितद्वैतप्रतप्रणाशिनीं समस्तसंवित् मयपूर्णचित्पथा। एतावता क्रमवासना शुभा क्रमवासना विरुद्धहीन क्रममार्गशोधिनीं क्रमविरुद्धहीन मार्गस्य शोधिनीम्। अत्र अस्मिन् अक्रमेण यद्वा तत् विरोधं मुख्यसिद्धान्त विरुद्धं यत्किमपि भवति, किमपि आचर्यते, तस्य शोधनं मनया वासनया भवति, क्रमवासनया। हिता हितत् हित आहित द्वैतपथ प्रणाशिनी। हितम् अद्वैतम् अहितम् अहितं द्वैतम् हितं द्वैत हितम् अद्वैतम्। तो हिताहित हिताहिताद्वैतपथः हिताहित हेतुभूतां द्वैतपथं प्रणाशिनी अर्थात क्रमवासना समस्त सम्मित मय पूर्णचित्पथा। समस्त सम्मितमय सम्मिलमय पूर्णचित्पथा क्रमवासना अस्मिन् स्तोत्रे मया ग्रन्थकृता ग्रन्थकारेण शिवानंद मुनिना प्रतिपादिता। सूत्राणामपि सप्त्याः सप्तत्या सुभगोदय वासना शिवानंदेन रचिता विदुषां प्रपतां महत्। इदानीं सौभाग्यहृदयं नाम कश्चित् सूत्रं वर्तते, तञ्च अध्येस्यामः। अद्य रामचन्द्रमहाभागः न आगतः, काश्यां प्रस्थितः वा? रामचन्द्रजी न सन्ति किम्?
तन्मः परमं नौमि कृत्यै पञ्चभिरङ्कितम् अशेषविश्वाभेदात्मा पूर्णाहन्तात्मकं शिवम्। पंचकृत्यैः अंकितं तन्मः परमं महः प्रकाशं नौमि। तो प्रकाशः यथा कार्येणैव तज्ज्ञातुं शक्यते। पंचकृत्येभ्यः उत्पत्तिस्थितिलयतिरोधान अनुग्रहेभ्यः यः अंकितः अर्थात तेभ्यः उपलक्षितः अशेष विश्वाभेदात्मा संपूर्ण विश्वस्य अभेदात्मा पूर्णाहंतामयं शिवं महः परमं महः नौमि। त्रिधा विभक्तं यद्वस्तु स्तोत्रस्तुत्यस्तुतिक्रमात् एकस्मै महते तस्मै नमः सकलचक्षुषे। अत्र सकलचक्षुषे अर्थात यस्य विश्वोन्मेषदशायां देशिकवर्यस्य यावान् प्रसरः पूर्णाहन्त विश्वोन्मेषदशायां देशिकवर्यस्य यावान् प्रसरः कलिलावस्थायां यावत् यावान् प्रसरः आगत नारायण नारायण कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः देशिकः नित्यमनुदृक्शक्तिधामः भवति। उक्तम् उपनिषत्सु विज्ञातारं वा रेकेन विजानीयात् नित्यमलुशक्तिधाम्ना इति विज्ञातारं यत्र वर्तते अविनाशित्वात् न दृशुर्दृशेर्विपरिलोपो विद्यते अविनाशित्वात्। दृशुर्दृशेर्विपरिलोपः न विद्यते अविनाशित्वात्। स एव अविनाशी गुरुः। तस्य कलिलावस्थायां कारणावस्थायां निहितस्य बीजरूपस्य विश्वस्य विश्वे सति यावान् चक्षुषः प्रसरः भवति कलिलावस्था विश्वोन्मेषदशायामपि तावान् भवति। इदानीं विश्वप्रसरानुप्रसर दशायां विश्वं इदानीं सम्पूर्णं प्रसृतं महदादिक्रमेण तत्सर्वं विश्वप्रपञ्चं इदानीं प्रसृतं तदानीमपि तस्य तावानेव चक्षुषः स्थानः भवति। विश्वे असति न निमुच्यते विश्वे सति दैर्घ्यम् अर्थात् तस्य स्फारः न भवति चक्षुषाम्। त्रिधा विभक्तं यद्वस्तुः यद्वस्तुः स्तोत्रस्तुतिक्रमेण एकस्यैव त्रिधा भेदः वर्तते। यत्र स्तुत्यः भिन्नं स्तोत्रं तस्य भेदावः पूर्वकं स्तुतिः और यत्र स्तोता आत्मनः स्तोतु स्तुत्यस्य भेदाग्रहपूर्वकं स्तवनं करोति तत्र भवति सद्वितीयत्वाभ्यागमः। सद्वितीयत्वं तत्र प्रसज्यते। ये कसमै महति तस्मै नमः सकलचतुर्तिसृषु यदि कश्चित् भेदः नास्ति। यथा गुरुशिष्यपदे स्थित्वा स्वयमेव सदाशिवः तत्र ज्ञानावतारसिद्ध्यर्थं तन्त्रं समवतारयत्। गुरुः अपि सदाशिव एव शिष्यः अपि सदाशिव एव। ज्ञानम् अपि सदाशिवस्य ऐक्यम् आत्माभेदेन अभ्युपगमः और तस्य तत्र भेदः न भवति। एवं स्तुतिः स्तोत्र स्तुत्य और स्तोता येषु भेदः नास्ति। एक एव स्तुत्य स्तोत्र स्तुति भेदेन एक एव त्रिधा यः प्रकाशः विभक्तः तस्मै महसे सकलचक्षुषे एकस्मै नमः। तो तत्र यदि एवं शंका स्यात् यदि एक एव तर्हि तत्र नन्द्रनम्य भावः स्तुत्य स्तोत्र भावः न सिद्ध्यति। तो एकः कथं तर्हि एव पूर्वमेव उक्तं एकः महः एकः वस्तुः यः त्रिधा विभक्तः तस्मै नमः। सकलचक्षुषे तत्र यः सर्वान् प्रमात्र प्रमाण प्रमेय त्रिस्त्रीणां ग्राहकत्वात् त्रयाणां ग्राहकत्वात् प्रमातृत्वात् सकलचक्षुषे त्रयाणां प्रमातृत्वं भवति परप्रमातु। अपरप्रमा एव
प्रमात्र प्रमाण प्रमेय भेदेन तथा भेदमापन्नः। यः एक एव त्रयाणां रूपेण रूपं विभर्ति स भवति सकलचक्षुः। स्मरामि तां परां वाचं पश्यन्त्यादिक्रमाश्रयां नानाविधरसाकारां महानुभवरूपिणीं। पश्यन्त्यादिक्रमाश्रयां परां वाचं स्मरामि। तत्र परा वाक् इत्यस्य स्मृति प्रत्यय सम्यक् स्मरण बीजः प्रसिद्ध्यति इति परात्रीशिकाग्रन्थे लिखितम्। भङ्ग्या एवं विसूच्यते यत् सर्वेषामेव मातृकाक्षराणां सम्बन्धी शाब्दी आर्थी सृष्टि बीजभूतत्वात् तस्य स्मृति वृत्त्या अस्य नित्य संबंधः वर्तते। सदा ज्ञाता चित्तवृत्तयः इति औपयोगिनः। तो तां परां वाचं स्मरामि। जो परावाचः अहमर्थभूत परमेश्वरात् अविनाभावभूत तस्याः स्मरणम् इदन्तया स्मरणं न भवति। अत एव अत्र प्रत्यवमर्श एव स्मरणम्। स्मरामितां परां वाचं पश्यन्त्यादिक्रमात्। तत्र शब्दार्थयोः ईषत् भेद मुकुलित स्फुटित और स्पष्टत्व भेद दशासु शब्दार्थयोः तस्य प्रसरदशायां या परावाक् प्रसरदशायाम् अपि या अविकृता भवति। अत्र परायाः पश्यन्त्यादिदशासु विवर्तः भवति अतत्त्वतो अर्थतः परिणामः। अतत्त्वतः अर्थ परावाचि विकृति न आश्चान्यता यद्वा शब्दार्थयोः भेदः परावाचि न आयाति। किन्तु पश्यन्त्यादिक्रमे पश्यन्त्यादिदशासु सा एव परावाक् ईषत् बहिर्मुखतामापन्ना यद्वा एकान्तता बुद्ध्यवच्छेदम् अवच्छिन्नतां प्राप्तः यद्वा वैखरी खरत्वं प्राप्ताः वैखरी इत्यादि रूपेण सा एव प्रसरति तस्या एव विवर्तः। किन्तु तत्र अतत्त्वतो अन्यथा परिणामः। अतत्त्वतो अन्यथा परिणामः परायाः अतत्त्वतो अन्यथा परिणामाः पश्यन्त्यादि पश्यन्त्यादयः नानाविधरसाकारां महानुभवरूपिणी। नानाविधरसाकारां तत्र विष्णुवैचित्र्यं नीलपीतादिवैचित्र्यं सुख नीलादि वैचित्र्यं संसारे यद् वर्तते तत् पश्यन्त्यां वर्तते। परायदानि पश्यन्त्यां सम्पूर्णं विश्वं मयूराण्डरसन्न्यायेन पश्यन्त्यां निगृहीतं वर्तते। तर्हि एव नानाविधरसाकारं महानुभवरूपिणी। महानुभवः परामुद्दिश्य अहमर्थ एव स्वात्माभेदेन प्रत्यवमर्श एव महानुभवः तद्रूपिणी। देशकालपदार्थात्मा यद्यदवस्तु यथा तदा यथा यथा तत्तद्रूपेण या भाति तां श्रये संविधिं कला। संवितकला अत्र सादाख्यकला भवति। देश काल पदार्थात्मा यद्यद वस्तु देशः कालः पदार्थ इत्यादि रूपेण यद्यद वस्तु यथा यथा तत्तद रूपेण भाति तां संविधिं कलां श्रयेत्। अर्थात संविधि कला सदाशिवे स्वकलान्ते ये अत्र सदाशिवस्य यः अन्तिमा सप्तदशमी कला भवति सा भवति सादाख्या कला। तस्यां यत्किमपि अन्यत् षोडशसु कलासु देशकाल इत्यादीनां यदा यथा यथा येन रूपेण आभासः भवति तद्भवति अनया कलया एव। तां श्रिये सांविधिं कलां देशकाल पदार्थात्मा यद्यद वस्तु यथा यथा भाति तस्मात् शब्दार्थ चिंतासु न सावस्था नया शिव। अत्र संविधि कला अर्थात स्पंद शक्ति संविद शक्ति देश काल पदार्थ इत्यादि रूपेण यद विभाति सा संविद शक्ति कला इत्यस्य द्वारेणैव विभाति। स्वयं तो स्वपरावभासकत्वं तो अचितः
न भवितुमर्हति जड़ जड़ा जड़ा जड़स्य जड़ाजड़स्यपि तत् न भवितुमर्हति तथैव तां संविधिं कलां चिद्रूपिणीं संविधिं कलां नौमि श्रये आश्रयामि मूलादिपिलपर्यन्तं महात्रिपुरसुन्दरी या तनुस्ते तडित्प्रख्या तां भजे भवशातिनीम् भवशातिनीं तडित्प्रभां तनुः तां भजे। तत्र विज्ञानभैरवी प्रयोगः वर्तते, उपायः वर्तते। मूलाधारे शक्तिः पीवरा भवति। पिहिता ये महिलादयः पीवरा भवन्ति। स्थूलकायाः अतीव स्थूला भवति। उपरि उपरि गच्छन् शक्तिः सूक्ष्मतरा भवति। स्वाधिष्ठाने सूक्ष्मा, मणिपुरे अतीव सूक्ष्मा, अनाहते सूक्ष्मतरा और तत्र विशुद्धिचक्रे भवति। कृषकायाः आज्ञायां भवति तडिल्लेखा तन्वीम् और सर्वान्ते बिलपर्यन्तं ब्रह्मबिले सा केवलं तडिल्लेखा तन्वी भवति। केनोपनिषदि वर्तते रामचन्द्रमहाभागा एवम् आचार्य। इत्यनी निमिषत् आ हाँ सत्य। य इति अनी निमिषद एक निमिष पर्यन्तं केवलं तडिल्लेखावत् सौन्दर्यहर्यामपि उक्तं भगवता आचार्येण तडिल्लेखा तन्वीं तपनशिशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा अन्तः पश्यन्तो ददति परमाहलादलहरी। एवम् आचार्य। एवम्। द्वादशान्ते भगवती अतीव सूक्ष्म तडिदाभा कृशांगी भवति। तडिल्लेखा तन्वी आयव तडिल्लेखा तन्वी केनोपनिषदि इत्यनी निमिषदा इत्यनेन उपस्थापिता। मूलादिबिलपरि या तनुस्ते तडितप्रख्या तां भजे भवशातिनीं। भवशाति यथा स्वयं भगवती मूलाधारे स्थूल शरीरिणी भूत्वा उपरि उपरि गच्छन्तीं और सहस्रारे अतीव सूक्ष्मा भवति तो तदैव भवशातिनीं संसारम् अपि निशातयति साण इत्यादौ यदि तीक्ष्णं करोति तो तस्मिन् भव पंचमहाभूत पंचतन्मात्रा ज्ञानेन्द्र कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि अंतःकरण और कलजुग पंचकम षट्त्रिंशत् तत्त्वेषु उपरि उपरि गच्छति सा संपूर्णं भवजालं शातयति निशातयति। क्वचित् उपनिषत् इति पदस्य एवं व्युत्पत्तिः वर्तते। केनोपनिषदि उपनिषद ये तो इमाम उपनिषद ब्रह्म विद्यां स्वात्मा भेदेन अभ्युपगच्छन्तो सन्तः तेषाम् अविद्या रोगादि दुःखान् नितरां शातयति निशातयति। एवम् आचार्य। निशातयति नितरां शातयति उपपूर्वकं क्विबन्तस्य सदैर एवं अर्थस्य स्मरणात्। तत्र उपनिषद इत्यत्र भवति निशातनम् अविद्या संसार रोगादि दुःखान् शातयति निशातयति भवं निशातयति अर्थात नाशयति। योनौ कनकपुञ्जाभं हृदि विद्युच्छटोज्ज्वलम् आज्ञायां चन्द्रसङ्काशं महः तव महेश्वरी। योनिः त्रिकोणम् त्रिकोणचक्रे कनकपुञ्जावं कनक सुवर्ण सदृशं सुवर्ण तत्र आपरणखाग्रात्तपति योषौ अन्तरादित्ये पुरुषः हिरण्मयः तादृशं कनकपुञ्जसदृशं योनौ त्रिकोणे मूलत्रिकोणे हृदि हृदयकमले विद्युच्छटोज्ज्वलम् आज्ञायां हृदये और आज्ञायां योनिः यत्र मूलाधारे योनिः वर्तते चतुष्पत्रान्ते तस्य कर्णिकायाम् एका योनिः वर्तते। कौलिकानां मते सा योनिः स्वादिष्ठाने भाव्यते किन्तु प्रायशः मूलाधारे एव योनिः भाव्यते।
यक्षतपत्रं कमलमुदितं तस्य या कर्णिकाख्या तस्मिन्नन्तः प्रथितमुदरि तस्मिन् योनौ प्रथितमुदरे यत्तदोङ्कारपीठं तस्मिन्नन्तः कुजभरनतां कुण्डलीतः प्रवृत्तां श्यामाकारां सकलजननीं सन्ततं भावयामि। ಈ ಕೌಲಿಕಾನಾಂ ಮತೆ ಕುಂಡಲಿನಿ ಶಕ್ತಿ ಮೂಲಂ ಆರಭ್ಯ और स्वादिष्टानुपर्यन्तम् उत्थाप्यते ततः पुनः मूलाधारे तस्य विश्रान्तिर्भवति अस्य ते प्रायशः ते सारस्वताः भवन्ति तेषां वाक्सिद्धिः जायते किन्तु अत्र योनि इति पदेन यतोहि योनिः हृदयम् और आज्ञा तत्र येषु योनि मूलाधारे कनकपुञ्जाभं सुवर्णवर्णं हृदये विद्युत् लेखावत् तत्र विद्युच्छटावान् और आज्ञायां चंद्र संकाशम चंद्रवत् चंद्र सदृशम आज्ञायां महस्तव महेश्वरी तो कनक पंजाभम वह्नि चक्रम हृदये विद्युच्छटा भवति विद्युच्छटोज्ज्वलम अत्र मन्ये सूर्यस्य अत्र रश्मयः भवन्ति हृदय कमल हृदय चक्रे और आज्ञा चक्रे चंद्र संकाशम तव महेश्वरी हे भगवती तव त्रिशिषु धामसु एवं विधा आभा भवति प्रसृतामृतरश्म्यौघसन्तर्पितचराचरं भवानी भवशान्त्यै त्वां भावयामि अमृतेश्वरी। यह एक श्लोक आगतः दिवाकर जी गतः ये भावयन्त्यमृतवाहिभिरंशुजालैः आप्यायमान भुवनामृतेश्वरीं त्वां ते लङ्घयन्ति ननु वातरलङ्घनीया ब्रह्मादिविसुरवरैरपि कालकक्ष्याम्। अमृतेश्वरी भगवती सूर्यमण्डलाभ्यन्तरे भाव्यते। सूर्यमण्डलात् यथा अत्र कन्द इत्यादिभ्यः त्रिः चतुर्दश सप्तति द्वासप्तति सहस्र इति क्रमेण नाड्यः निस्सरन्ति तथैव सूर्यमण्डलात् अपि नाड्यः निस्सरन्ति। व्यष्टि शरीरे यथा नाड्यः भवन्ति तथैव समष्टि सूर्येऽपि नाड्यः भवन्ति। तासां मध्ये भगवती अमृतेश्वरी रूपेण तिष्ठति। तर्हि ये प्रोक्तं प्रसृतामृतरश्म्यौघसन्तर्पितचराचरं तेभ्यः तेषां रश्मी जालद्वारेण अमृतस्य रश्मयः प्रसरन्ति। अमृतस्य रश्मिभिः चराचरं सन्तर्प्यते। प्रसृता अमृतरश्म्यौघ सन्तर्पितचराचरं भवानी हे भवानी भवशान्त्यै त्वं भवतापस्य शान्त्यर्थं त्वाम् अमृतेश्वरीं भावयामि। एकास्तु वृद्धामृतेश्वरी शक्तिकूटस्य अधिष्ठात्री देवी वर्तते। सा वृद्धामृतेश्वरी सायं सन्ध्यायां ये श्रीविद्योपासकैः आराध्यते। किन्तु अत्र अमृतेश्वर्याः अमृतौघरश्मिभिः चराचरं अस्य तन्त्रागमेषु ये भावयन्ति अमृतवाहिभिरश्मिजालैः आप्यायमान भुवनामृतेश्वरीं तां ते लङ्घयन्ति ननु मातरलङ्घनीयं। भवशान्तिः अर्थात् ये कालकक्षा भवति ते लङ्घयन्ति ननु मातरलङ्घनीयां ब्रह्मादिभिः सुरवरैरपि कालकक्षा। ब्रह्मापि कालकक्षायां निपतितः भ्रमयति। यथा कालकक्षा भवति तत् ब्रह्मणः कालकक्षा तत्र प्रपञ्चसारे अधीतम् अस्माभिः भगवतः एकस्मिन् श्वासनिश्वासे ब्रह्मणः परिवृत्तिर्भवति। ब्रह्मा च शरीरमानेन चतुर्युगसहस्र परिमितं तस्य एकं दिनं भवति। एकसहस्र ब्रह्मणः परिवर्तने सति विष्णुः भवति। एवं क्रमेण ब्रह्मा विष्णु इत्यादयः अपि कालकक्षां लङ्घयितुं न शक्नुवन्ति। कालकक्षां केन लङ्घ्यते? यः अमृतवाही अंशुजालैः परिवृतां भगवतीम् अमृतेश्वरीं सूर्यमण्डलमध्यस्थां ध्यायते तेन कालकक्षा ब्रह्मादिभिः सुरवरैः अपि दुर्लङ्घ्यां कालकक्षां स लङ्घयितुं समर्थः भवति।
वर्णकलापदतत्त्वं मंत्रो भुवनमेव च इत्यद्वषट्कं देवी श्रीभाति त्वयि चिदात्मनि। ये कालकक्षा इति यदुक्तम् और भवशान्त्यै तद्भवः इति पदेन किम् अभिप्रेतम्? वो पंचभूतात्मकः वा शब्दस्पर्शरूपात्मकः वा संसारः यद्वा केवलं भावनामात्रं वा भोऽयं भावनामात्रं न किञ्चित् परमार्थतः यद्वा भव इति पदेन भवनानि एव तावत् सन्ति भूरादिलोकानाम् एव भव इति नाम भवति। तो एवं सति भवः नाम अत्र उच्यते षडत्वं षडत्व एव षडत्वा भवं भवति भवानि भवशान्त्यैकं तो कस्य भवस्य शान्तिः अस्माभिः प्रार्थ्यते इति वीप्सायां भवः नाम वर्णकला पदं तत्त्वं मंत्रो भवनमेव च अध्वषडकम् एव भव इति पदेन निर्दिष्टम्। त्वयि चिदात्मनि हे देवेशि भाति अर्थात वर्ण कला पद तत्व मंत्र भुवन रूपेण षडध्व रूपेण भवती एव विराजमान यद्वा भवति त्वयि चिदात्मनि हे भगवती त्वयि चिदात्मनि अध्वषडकं विभाति अन्तानन्त स्फुरत्ता स्फुरत्ता जयति जगति सा मंत्र राश्यंत वीरण मंत्र राश्यंत वीर्या हंतानंत स्फुरत्ता जयति जगति सा शांकरी स्पंद शक्ति मंत्र राशि तत्र मंत्र राशि इत्यनेन सर्वेषां ग्रहणं भवति वर्णानां कलानां पदानां तत्त्वानां मंत्राणां भुवनानां विमर्शार्थः प्रकाशार्थः इति सर्वं चिदात्मनि त्वयि अर्थात हे संवित् शक्ति भवति त्वयि एव सर्वं विभाति। अनाश्रितादिकालाग्निरुद्रान्तं चित्रमद्भुतम् उन्मीलयसि मातस्त्वं प्रकाश वपुषि त्वयि। अनाश्रित शिवम आरभ्य और कालाग्नि शिव कालाग्नि रुद्र पर्यंतम कालाग्नि रुद्रम रुद्रः भवति प्रथमः अंतिमः भवन पाताले और सर्वोपरि भवति अनाश्रितः। तो अनाश्रितम अनाश्रित कालाग्नि रुद्रयोर अंतराले यत् वैचित्र्यं वर्तते अद्भुतं वैचित्र्यं वर्तते तान् त्वम् उन्मीलयसि तत्सर्वं स्वप्रकाश वपुषि त्वयि उन्मीलय स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरणीम् आशिवान्तं जगदया स्वस्मिन् स्वात्मस्वभित्तौ त्वयि प्रकाशवपुषि हे मातः त्वम् उन्मीलयसि यतो तस्मात् प्रकाशात्मनः बहिर्भूतं किमपि नास्ति। तो यत्किमपि उन्मीलनं भवति अध्वप्रपञ्चस्य यद्वा कालाग्न्यादिशिवान्त भुवनानां तत्सर्वं प्रकाश वपुषि भगवत्याः अभ्यन्तरे भवति। स्पष्टं योगोवि जी स्वामी तस्मिन् स्वात्मस्वभित्तौ कलयति धरणीम् आशिवान्तं जगत्या यदिदं भासते देवी नामरूपक्रियात्मकं प्रकाश वपुषि तत्सर्वं नातिरिच्यते। यदि कार्यं कारणं कार्यं कारणं कार्यं कारणं नातिरिच्यते कारणात् कार्यं नातिरिच्यते। एवं कार्यभूतं नामरूपक्रियात्मकं यत्किमपि वर्तते तत्सर्वं प्रकाश वपुषि त्वत्तः नातिरिच्यते त्वयि एव सर्वं स्थितं त्वत्तः एव जातं त्वयि एव स्थितं त्वयि एव प्रविलीयते तेन तत्सर्वं नातिरिच्यते। नेत्रादि जालकोपान्ते हृदपदमासने लीलया वारं वारं त्वया देवी रूपादि मधुसेव्यते। ये नेत्रादि जालकोपान्ते काचित् उपासना पद्धतिः वर्तते। नेत्रादि नेत्रम् आरभ्य जाल नाड़ी जालस्य अभ्यन्तरे हृत्पद्मासने लीलया वारं वारं त्वया देवी रूपादि मधुसेव्यते। तत्र वारं वारं नेत्रादिद्वारेण नेत्रद्वारा जालको नाड़ीजाल रूपेण ये नेत्रयोः पूषा गांधारी और पूषा इति नाड्यः नाड़ी
स्तः तेषां द्वारेण हृतपदवासिनी लीलया वारं वारं त्वया देवी रूपादिमधु सेव्यते। तो शब्दस्पर्श रूपरसगन्ध आदिपिनेन सर्वेषामेव ज्ञानेन्द्रियाणां ग्रहणं भवति। रूपादिमधु सेव्यते। यथा भ्रमरादयः तत्र हृत्पद्मासने भ्रमराः तत्र गत्वा छिद्रादिद्वारेण बहिर्गत्वा पुष्पं पुष्पात् रसम् आयच्छन्ति। एवमेव वृत्तयः हृत्पद्मासनलीलया त्वया देवी तत्तद्वृत्त्यवच्छेदकत्वेन शब्दस्पर्शरूपात्मिका भूत्वा नेत्रादि शब्दस्पर्शरूप श्रोत्रचक्षुरसना जिह्वा घ्राण इत्यादिद्वारेण बहिर्निर्गत्य विषयरूपमधुः हे देवी त्वया सेव्यते। तत्र साधकस्य स्वयं कर्तृत्वभोक्तृत्वादीनि न भवन्ति। तत्सर्वं दिव्यामेव साधकेन न्यस्यते। संविद्येभ्यः समाक्रम्य विषयान् अमृतासवान् योगिनां प्रेषयन्त्यार्ये तत्पूजार्थं हि सर्वदा। अत्र संविद्येभ्यः समाक्रम्य विषयान् अमृतासवान् योगिनां अमृतासवान् संवित् तत्पूजार्थम् अत्र एवं वर्तते। एकः वर्तते अष्टावक्रगीतायां सेवन्ते कृतचाटव। ये शब्दस्पर्शादि विषयदस्यवः पुरा ये युञ्जानं युयुक्षुं भीषयन्ति स्म तेषां भिया स योगी समाधि गुहायां प्रविष्टः विषयादिभ्यः भीतः। ता एव विषयदस्यवः इदानीं बोधे संजाते ता एव विषयदस्यवः तं योगिनं सेवन्ते कृतचाटवः। चाटुकारादिवत् दासादिवत् ते विषयदस्यवः इदानीं स एव योगी इदानीम् आत्मनिष्ठ आत्मज्ञः भवति तं सेवन्ते। कथं सेवन्ते? योगिनां तत्पूजार्थं भगवत्याः संवित विमर्शमय्याः पूजार्थं योगिनां संविद्देव्यः शब्दस्पर्शरूपरस इत्यादीनां विषयान् अमृतासवान् प्रेषयन्ति। तत्पूजार्थं यथा भृतगाः चाटवः भगवत्यां देवालयादौ पूजार्थं केचन पुष्पाणि चिन्वन्ति, केचन धूपं निर्वहन्ति, केचन दीपादिकं सज्जीकुर्वन्ति। एवं योगिनां वृत्तयः हृदयादिद्वारेण तत्तत् इन्द्रियद्वारेण बहिर्निर्गत्य तान् विषयान् स्वीकृत्य भगवत्याः पूजार्थं हृदये तान् प्रापयन्ति। सर्वाशक्ति दर्शनस्पर्शनाद्या ये हाटकस्तंभभूतः भवान् हाटकस्तंभरूपः भवानेको वशिष्यते। एकः कस्मिंश्चित् स्तवने वर्तते सर्वाशक्ति दर्शनस्पर्शनाद्य। अब सर्वापि दर्शनस्पर्शनाद्य शक्तयः एकीभूत्वा और तत्र हाटकस्तंभभूते योगिनां हृदये ते निवसन्ति। अन्यत्र योगिनां तत्तत् विषयकरणेन्द्रियद्वारेण बहिर्निर्गत्य अमृतासवान् तत्र विषयेन्द्रियसन्निकर्षजन्य विषयान् गृह्णन्ति संविद्देव्यः। तत्पूजार्थं तथा आदाय ये संवित् तत्र पूजनं भगवत्यानन्दोल्लासविलास आस अपि देव्याः पूजनमेव। तर्हि उपरोक्तं भुक्त्वा पीत्वा यजेत् दुर्गाम् अनाशकेन केशवम्। तो योगिनां प्रेषयन्तार्ये तत्पूजार्थं हि सर्वथा। जगदीपान कृतोल्लास इत्यादिभिः उच्छलितम् आनन्दम् एव भगवत्याः संविदात्मिकायाः पूजनं भवति। सौभाग्य हृदयं गुह्यं शिवानन्देन योगिना समाराधन पूर्त्यर्थं सुतं सकलकाम। सौभाग्य हृदयं पुरा
अस्य नित्याषोडशीकारणवस्य टीकायां पूजासङ्केतादिकं तस्य विस्तरः पारमार्थिकं रहस्यम् उक्त्वा तस्य पूर्त्यर्थम् अर्थात् वासनां विना भगवत्याः पूजा अर्चनादिविधौ तस्य वासनां मनसि निधाय एव पूजनं क्रियते। अत एव तत्र रहस्यं परिशिष्टे दत्तं यद् गुरुमुखैकवेद्यत्वात् तत्र नित्याषोडशीकारणवस्य टीकायां सहैव तत्र न निगुम्भितम्। इति विरचितमेतत्त्रयीपुरं स्तोत्रमाप्तं प्रकटितपरमार्थं योगी वर्योपजुष्टं सकलदुरितरोगध्वंसनानन्यकार्यं प्रतीयजनविधानं सेव्यतां भक्तियुक्तैः। यदानीं प्रतीयजनं प्रतिवारं यदानीं भगवत्याः यजनं क्रियते तदानीं अस्य एनं मनसि संस्थाप्य एव यजनं क्रियतां तेन पूजामहोत्सवः भविष्यति। अच्छा तृतीयः अस्त्येव योगिनः ये यत्र अमृतानन्दयोगी अमृतानन्दनाथ विरचितं जयति ज्योतिरनुत्तरमिदमखिलं यस्य भासते भासा सा भासयति यन्न भानुर्नश्चिता भानुः कुतो विगतभानुः। अनुत्तर ज्योतिः यस्य भासा भासते ये अनुकृते इति अस्मिन् अधिकरणे अनुकृतेरिति वादरायण अनुकृतिः तस्य भासा सर्वमिदं विभाति नैनं विद्युतो भाति कुतोऽयमग्निः। स्वयं अग्निज्योतिः अग्निः सूर्यः चन्द्रमा और तारकाः स्वयं एनं भासयितुं न शक्नुवन्ति किन्तु यस्य भासा एतान् भासते एते भासन्ते भासते तस्य नाम तस्य अत्र जयकारः क्रियते अमृतानन्दयोगिना। सा भासयति यन्न भानुर्न शीतभानुः कुतो बृहद्भानुः। बृहद्भानुः अग्निः तं न भासयितुं न शक्नोति शीतभानुः भासयितुं न शक्नोति भानुः अपि भासयितुं न शक्नोति। एतेषामेव प्रत्युत यस्य भासा भानं भवति तस्मै अनेन अमृतानन्दनाथेन ये क्रियते जयकारः अर्थात् तस्य स्तवनं क्रियते। स्वाभाविकी स्फुरत्ता विमर्शवपुरस्य विद्यते शक्तिः सैव चराचरमखिलं जनयति जगदे तद् अवति संहरते। अस्य प्रकाशात्मनः परमेश्वरस्य शक्तिः स्वाभाविकी शक्तिः अकृत्रिमा शक्ति अकृत्रिमहङ्कारूप प्रत्यवमर्शात्मिका शक्तिः विमर्शवपुः स्फुरति। सा एव विमर्शशक्तिः संपूर्णं चराचरम् अखिलं जनयति और जगदेतद् अवति उत्पन्नस्य जगतः पालनं करोति तदनन्तरं संहारम् अपि करोति। तस्य निरुपाधिमूर्ते निखिलातीतस्य नित्यत्रिपुरस्य संसारमोह संभ्रम संगतिर् अनयैव संततं भवति। अनया एव शक्त्या संवित शक्त्या स्वविमर्श ये संवित शक्त्या तस्य निरुपाधिमूर्तेः निखिलातीतस्य स्वतः प्रकाशात्मा स्वप्रकाशात्मा परमेश्वरः निरुपाधिक संविदेव कामेश्वरः। तो तस्मिन् उपहितं यत् चैतन्यं तस्य मूर्तेः निखिलातीतः संपूर्णं तत्र अध्वप्रपञ्चातीतः अध्वातीतः भवेत् शिवः अध्वप्रपञ्चातीतः निरुपाधिक संविद रूप परमेश्वर स्वप्रकाशात्मनः नित्यतृप्तस्य। नित्यतृप्तः किं तत्र नित्यतृप्तस्य क्वचित् जगज्जनमादि हेतुत्वं न भवति। तत्र नित्यतृप्तस्य जगज्जन्मादि हेतुत्वाभावात् तस्य कार्यत्वं स्वतः पंचकृत्यकारित्वं पंचकृत्य तत्र पंचकृत्यानि न सिद्ध्यन्ति। संसार मोह संभ्रम संगतिः अनयैव संततं भवति। अनया एव शक्त्या संप्रकृतः तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षयक्षमतमां मूर्तित्रयीं ताम्नो। एकः शिवः एकः शिवः यावत् मायिकगुणानां सम्पर्कः न भवति तावत् सत्यज्ञानमयः परब्रह्म एव स भवति।
यदानीं मायिकगुणानां मायायाः संसर्गे सति परब्रह्मणि उमाश्लेषतः उमया शक्त्या उपर्युक्तया विमर्शवपुरूपिण्या स्वाभाविक्या स्फुरत्तया यदानीं सम्पृच्यते तदानीं तस्य भवति जगज्जन्मादिहेतुत्वं। नो चेत् शुद्धप्रकाशात्मनः क्वचिदपि जगत्कर्तृत्वं कथमपि न स्यात्। उक्तं कारिकासु दैवस्येष स्वभावोऽयम् आप्तकामस्य का स्पृहा। यः नित्यतृप्तः आप्तकामः तस्मिन् स्पृहाया भावात् किमपि जगज्जन्मादि व्यापारे तस्य चेष्टा न भवितव्या। किन्तु तस्य संसारमोहसम्भ्रमसङ्गतिः तत्र स्वप्रकाशात्मना अवस्थितेः उत्कृष्टत्ववीक्षया एवमुच्यते। संसारमोहसम्भ्रमस्य सङ्गतिः अनया एव संवितशक्त्या भवति, तन्ततं भवति। तय्यं तदैकरस्यात् परा परामर्शरूपिणी शक्तिः, सा शक्तिः तदैकरस्यात् ऐकरस्यं भवति अविनाभावः। यस्य विना यस्य विना अन्यस्य स्थितिर्न भवति, स्थितिर्न भवति, तद्भवति ऐकरस्यं। परा परामर्शरूपिणी शक्तिः स्वस्वातंत्र्य उल्लास स्पंदादेप्यनेकदा वितता। सा परा शक्तिः या परमेश्वरेण अविनाभावापन्ना, सा प्रायशः स्वातंत्र्यशक्ति इति त्रिकशास्त्रे तस्याः स्वातंत्र्यशक्ति इति नाम भवति। किन्तु सा एव स्वातंत्र्यशक्तिः पंचधा ज्ञानेच्छा क्रिया चित्परा इत्यादि रूपेण पंचधा स्वात्मानं विभजन। तत्र विभागे सत्यपि तस्यां वस्तुतः भेदः पारमार्थिकं न भवति। अस्मिन् शैवपरिभाषायाम् अस्य बहु आगरः विस्तरः वर्तते। स्वस्वातंत्र्य उल्लासस्पंदादि स्पंदात् एकापि अनेक एका स्वातंत्र्यशक्तिः। तत्र मतान्तरे सा एव इदानीं सशिक्षोन्मेषेण उच्छूना भवति स्वातन्त्र्यशक्तिः, सा एव अनेकप्रकारा भवति। उपरि अस्मिन् तन्त्रे तु शृङ्गाटकारा भवति। ज्ञानेच्छा क्रिया चित्परा वामा ज्येष्ठा रौद्री अम्बिका इति रूपेण आविर्भवति। स्वातन्त्र्योल्लासस्पन्दः वशात् सा एकापि अनेकधा तत्र त्रिप्रकारा पंचप्रकारा इति प्रस्थानभेदेन यथा स्यात् तथा वितता विस्तीर्ण। सर्वादौ किं भवति? प्रथमं पश्यन्त्यादिप्रकारभेदप्रपञ्चिताकारा विष्णुत्तीर्णानाहतनादमयी सैव मातृका जाता। पराशक्तिः परमेश्वरेण अविनाभावभूता यदानीं सशिक्षोन्मेषसम्पन्ना भवति, अर्थात् सशिक्षोन्मेषवशात् सा एव भगवती पश्यन्ति इति रूपेण स्वात्मानं परिणमति, विवर्तते वा। तदानीं तस्य प्रकारभेदः प्रपञ्चिताकारा विश्वोत्तीर्ण। भेदप्रपञ्चिताकारा तस्मिन् अभ्यन्तरे एव मयूरस्य नीलपीत शिखिपिच्छादि अवयवानां तत्र मयूराण्डरसे यथा ते सर्वे निहिता भवन्ति, निगुम्भित तत्र निहिता भवन्ति, एवमेव तस्मिन् विश्वोत्तीर्णा विश्वं तत्र बीजरूपेण मयूराण्डरसन्यायेन तस्मिन् स्थितः, ततः अनाहतमयी सा अनाहतनादरूपेण। तस्मात् मातृकाः तत्र अकचटादि अष्टवर्गाः आदिक्षान्त अक्षमाला अकारादि हान्त अहमर्थ रूप मातृका तस्मात् समुपपद्यन्ते। अखिलमनाहत मूर्तिरमातीत्युत्तीर्ण स्वरूपिणी तरति कायति नाना नाम प्रपंचेन मातृका देवी। अखिलम अनाहत मूर्तिर्माति, तत्र मातृका इति पदस्य अत्र व्युत्पत्तिः वर्तते। अखिलम अनाहत मूर्तिम् अनाहते नादात्मनाया परिणमति। अस्य एकः श्लोकः वर्तते अस्मिन् पञ्चस्तव्याम्। आनन्दलक्षणम् अनाहत नाम्नि देशे नादात्मना परिणतां तममूर्तिरेषे। प्रत्यङ्गमुखेन मनसा परिचीयमानाः शंसन्ति नेत्रसलिलैः
पुलकैश्च धन्या सा मूर्तिः भगवत्याः सा मूर्तिः अनाहतमूर्तिः मातृका रूपेण मातृका रूपं विभर्ति। सा मातृका किं मातृका इति तत्र अनाहत माति उत्तीर्णरूपिणी मकारेण उत्तीर्णरूपिणी अर्थात विश्वप्रपञ्चं प्रपञ्चोत्तीर्णा भवति माँ। और कायति उत्तीर्ण स्वरूपिणी तरति इति मातृका कायति नाना नाम प्रपंच रूपेण इति मातृका देवी। ये अग्रे य का इति पदं भवति तत्र कायति नाना नाम प्रपंचेन तयति तरति त्रि धारण प्लवनयोः इत्यनेन तारणम् और मा इत्यनेन मा इति उत्तीर्ण स्वरूपिणी प्रपंचोत्तीर्ण स्वरूपिणी तरति तारयति कायति इति मातृका इति मा त्रि और का एतेषाम् अक्षराणाम् अत्र प्रोक्तं किं नैरुक्तिकी व्युत्पत्तिः। निजभागाः निजभाग निजभागा हविरभागा पर्यास समासैकरस्य भेदमयी एकाप्येकादश एकादशधा जाता माता परैव पश्यन्ति। तो एकादश मन्ये ये संयुक्ताक्षर षण्डाक्षरान् व्यावृत्य एकादशाकारा भवति। ए इति षण्ड चतुः षण्डाक्षरान् अगणयित्वा एकादश एव अक्षराणि अवशिष्यन्ते। निजभागा हविरभागा पर्याय समासैक रस्य भेदमयी पर्यास समासैक रस्य भेदमयी एकापि एका सती एका इव सा पश्यन्त्यात्मना अनाहतनादात्मना परिणता भगवती या मातृकाक्षराकारा बुभूषि सा एकादश प्रकारा जायते। एकादश जाता माता परैव पश्यन्ति। अत्र एवकारेण पश्यन्ति दशामापन्ना परा परा एव भवति इत्यपि भङ्ग्या सूच्यते। पश्यति सर्वं स्वात्मनि करणानां सरणिमपि यदुत्तीर्णा तेनेयं पश्यन्ति इति उत्तीर्णा इत्यप्युदीर्यते माता। अति कोष्ठके मन्ये प्रक्षिप्तं वर्तते। तथापि पश्यन्ति इति पदस्य व्युत्पत्तिः पश्यति सर्वं स्वात्मनि करणानां सरणिमपि यदुत्तीर्णा। स्वतः एभ्यः अतीता सति यः स्वात्मनि स्वाभ्यन्तरे करणानां सरणिमपि तत्र ज्ञानेन्द्रियकरणानां मन्तः बहिष्करणानां सरणिः यत् तत्र अर्थात् तत्र ग्राह्यग्राहक भेदानाम् अपि स्वयं पश्यन्त्याम् एव निगृहीतत्वम् अत्र सूच्यते। तेन इयं पश्यन्ति इति उत्तीर्णा इत्यपि उदीर्यते माता। स्वयं स्वस्मिन् पश्यति वाक्यैव पश्यन्ति वदति। ये अस्मिन् ताण्ड्यमहाब्राह्मणे यद्वा शतपथब्राह्मणे वर्तते। वाग्घैव पश्यन्ति वदति। पश्यन्ति इति नाम कथं प्राप्तं यतो हि स्वस्मिन् स्वाभ्यन्तरे मयूराण्डरसन्यायेन विश्ववैचित्र्यं पश्यति अवलोकयति स्वात्माभेदेन अवलोकयति। यदा काचित् गर्भिणी गुर्वी अर्वकं डिम्भं कुक्षि स्थितं डिम्भम् अवलोकयति स्वस्मिन् अंतर्भावित स्वस्मिन् स्थितम् अवलोकयति तथैव सम्पूर्णं विश्वजातं सा अवलोकयति। ब्रह्मांड भाण्डोदरी इत्यपि उक्तम्। ब्रह्मांड भाण्डोदरी इत्यस्य को अर्थः शर्मावः? सर्वं ब्रह्माण्ड एव उदरं यस्याः सा ब्रह्माण्ड भाण्डोदरी। अन्तःस्थले एव सर्वं अन्तर्गतमेव सर्वमस्ति। सर्वरूपिणी एकैव सा विश्व। तो सा एव सर्वं स्वात्मगतं यदानीं पश्यति तर्हि एव तस्याः वाग्देवताया यद्वा संवितशक्त्याः अभिधानं शक्तेरभिधानं भवति। पश्यति सर्वं स्वात्मज। एवं
पश्यन्त्याः परमार्थः स्वावयवापि अवयवाष्टयो अष्टवामा ताभ्यः समष्टिरूपे न सामरस्यं च तत्त्वतो भिन्नम्। पश्यन्त्यां तु साधु तत्र षट्करणानां सरणिः यत्किमपि वेद्यं वेदतं तत्सर्वं वेद्यं वेदकम् और वेदनं तत्सर्वम् एकस्मिन् पश्यन्त्यामेव ऐकरस्यम् ऐकलव्यम् एतेषां भवति पश्यन्त्यां। किन्तु पश्यन्ती एव मध्यमा दशामापन्ना ईषत् बहिर्मुखतया प्रसृता सा पश्यन्ती तत्र यदि अष्टधा पश्यन्त्यः परमार्थः स्व अवयवा सा पश्यन्ती स्व अवयवान् परमार्थतः अवयवान्। अत्र उपरि एकादशतः स्वराणां षण्डवर्जस्वरान् अपेक्ष्य एकादश भेदा इति उक्तम्। अत्र अष्टवर्गरूपेण अष्टयो अष्टवामा वामाद्याः वामा ज्येष्ठा अंबिका रौद्री और ये परा पश्यन्ती मध्यमा तर्हि अपि अष्टसंख्या न पूर्यते। अत्र अष्टवर्ग एव तावत् अभिप्रेतं ब्रह्मादि अष्टकम्। पश्यन्त्या परमार्थः स्व अवयवाः ब्रह्मादि अष्टकम् अवर्गस्य अष्टवर्गं परमार्थतः भगवत्याः अभेदेनैव भगवत्यां स्थिताः। पश्यन्ती अष्टवर्गानाम् अष्टवर्गस्थितान् मातृकान् स्वात्माभेदेन समष्ट स्वात्मा सामरस्यं च तत्त्वतो भिन्नं। स्वात्माभेदेन एतान् अवलोकयति पश्यति अतएव पश्यन्ति ताभ्यः समष्टिरूपेण सामरस्यं च तत्त्वतो भिन्नम्। समष्टिरूपे एतेषाम् अष्टदेवतानाम् अष्टवर्गाणाम् अधिष्ठात्रीणाम् और यः सामरस्यापन्ना परावाक् तेभ्यः एतेषां भेदः न भवति अतएव तत्त्वतो भिन्नम् न तत्त्वतो भिन्नम् अतएव अत्र परिणामः विवर्तः भवति अतत्त्वतो अन्यथा परिणामः। एकैकरस्य रूपा परा पराष्टांशमातृपरमार्थाः ताभ्याम् अनाहताख्यानादमयी मध्यमा अभवन्माता। एकः ताभ्याम् अनाहताख्या अनाहतरूपेण स्वात्मानं तत्र हृदयादि अनाहतचक्रसम्बन्धात् अनाहता सा एकैकरस्य रूपा परा अपरा मातृपरमार्थ परा एव अत्र अपरा भवति अपरा पश्यन्ति इत्यादि दशामापन्ना और तदनन्तरम् अष्टांशमातृपरमार्था अष्ट अगचटकपयश इति अष्टवर्गरूपेण अष्टांशभूता परमार्थमात्रा ताभ्याम् अनाहताख्या नादमयी ताभ्याम् अष्टवर्गेभ्यः अष्टवर्गाणाम् अधिष्ठात्रीभ्यः नादमयी मध्यमा अभवन्माता। तत्र ईषत् नाद इत्यस्य पश्यन्ती दशायामपि नादः किन्तु मध्यमा दशायां नादः स्फुटतरः भवति। मध्यमा अभवन्माता स्थानादिभिः अहतत्वात् अनाहत किं स्थानादिभिः अनहत्वात् कंठ तालु उरः इत्यादिभिः ओष्ठ दंत जिह्वा इत्यादिभिः अहतत्वात् अत्र वायोः शब्दब्रह्मणः एभ्यः तत्र कस्यापि कस्यापि स्थानात् केनापि कंठताल्वादिकरणेभ्यः वाचां हननं न भवति न निपीड्यते अतएव अहतत्वात् बुद्धिव्यापारमात्रबोध्यत्वात् तत्र वचोभि उपरतायां वैखर्याम् और केवलं बुद्धिमात्रिक यत् भवति बुद्धिनिर्भासमात्रं तत् सा भवति मध्यमा। माता अनाहत नाम सूक्ष्म विकृतादिनाद नवकमयी तत्र नवनादाः भवन्ति। अत्र नवनादानाम् अन्यत्र भवति चिणी चिञ्चिणी इत्यादि क्रमेण मुरुज डिण्डभी इति नवमे नादे मेघध्वनिः भवति मेघगर्जनं भवति। चिणी चिञ्चिणी चिणी इति नादानां नवनादानाम् अविधानानि सन्ति। यद्वा ध्वनिश्च ध्वनिः
ध्वानश्च ध्वान्तश्च स्फोटाख्यः शब्द एव च झङ्कृतिः झङ्कारा झङ्कृतिश्चैव अष्टौ नादः प्रकीर्तितः। तो अत्र तु अष्ट एव स्वीकृतः। ये अष्टनादः भर्तृहरिणा अष्टौ एव नादाः स्वीकृताः। भर्तृहरिमध्ये कति नादाः सन्ति रामसाई महाभागा? भर्तृहरिमध्ये अच्छा ये क्वचित् व्यापृता अष्टौ नादा प्रकीर्तिता, किन्तु अत्र नवनादानां उल्लेख चिणीति प्रथमं प्रोक्तम्। चिणी इत्यादि आरभ्य मेघगर्जन नवमे मेघगर्जनम् इति पर्यन्तानां नादानां भवति मध्यमा इति स्थितिः। सूक्ष्मैव मध्यमेयं नादमयी स्थूलभावमापन्ना। तो सा मध्यमा वाक्येव नवनादात्मना आविर्भवति। द्वित्वचत्वारिंशत् वर्णात्मक वर्गनवकरूपेण पश्यन्तीव न केवलमुत्तीर्णा नापि वैखरीव बहिः। तो मध्यमायां पश्यन्तीवत् इति प्रपञ्चोत्तीर्णा मध्यमा न भवति, और वैखरीवद् बहिः श्रोतुं विप्रकृष्टेन के दिक्षु चलति इति वैखरी तत् तादृशी अपि मध्यमा न भवति। तर्हि किं भवति? स्फुटतर निखिल अवयवा, स्फुटतर निखिलावयवा मध्यगता मध्यमा तयोः अस्मात्। तस्मिन् पश्यन्ति वैखरी इति अंतरवर्तिनी स्फुटतर निखिल अवयवा, यस्मिन् सर्वाणि अवयवानि वाचां तत्र अवयवाः भवन्ति, अकचट तपयश इत्यादि वर्गाः, ते सर्वे स्फुटतराः प्रस्फुटाः भवन्ति। अत एव अस्य नाम मध्यमा। मध्यवर्तित्वात् पश्यन्ति वैखरी पश्यन् वैखर्योः मध्य अंतरवर्तित्वात् अस्य नाम मध्यमा। परापरया पादाष्टभ्यष्टात्मना च पश्यन्त्या मात्रा मध्यमया नववर्गात्मिकया च वैखरी च। परया अर्थात परावाक् या प्रकाशेन अविनाभूता सामरस्यापन्ना, अपरा पश्यन्ति पादादि अष्टव्यष्ट्यात्मना, पादादि अष्टव्यष्ट्यात्मना च पश्यन्त्या मात्रा मध्यमया। परायाः अपरायाः पश्यन्त्याः मध्यमया नववर्गात्मिकया च। नववर्गात्मिका नववर्गाः तत्र वामा ज्येष्ठा रौद्री अंबिका और परा पश्यन्ति मध्यमा इति नववर्गात्मिका वैखरी जाता वैखरी उत्पद्यते। वैखरी परया अपि जायते। तत्र उतैनङ्गोपादशन् नदशन्नदहार्य सदृष्टो मृडयातिनः इति अहमहम् इति अर्थः रूपेण सर्वत्र प्राणिषु सर्वेषां हृदये स्फुरति। तर्हि एव कस्यचित् अहमस्मि इति सर्वेषां प्रत्ययः भवति, अहं नास्मि इति न कोऽपि प्रत्येति। अत एव मध्यमया नववर्गात्मिकया च वैखरी जाता। स्थानकरणप्रयत्नैरविहत पवन प्रवर्तितारणत्वात् हतनामधेयमस्याभिहितं वर्णोदयक्रमः भिन्नैः। तो अत इति नामधेया भवति वैखर्याः, अनाहत भवति मध्यमा पश्यन्ति इति अनयोः, और हतनामधेयमस्याभिहितं वर्णोदयक्रमः भिन्नैः। ये वर्णस्य उदयः अकारादि ककारादि वर्णानाम् उदयः कथं भवति, तस्मात् जायन्ते, और येषाम् उद्भवः इत्यादि ये सम्यक् जानन्ति। के जानन्ति? ये नादानुसन्धाने पटवः, नादानुसन्धान पाटवजन्य सूक्ष्मादि स्तुति श्रवण द्वारा तेभ्यः वर्णानाम् उदयक्रमः अभिधा ज्ञायते, कार्त्स्नेन ज्ञायते। तेषां मते किं भवति? अस्य नाम अनाहत नामधेय। अस्य हत इति नाम भवति यतोहि तत्र स्थानकरण प्रयत्न इत्यादिभिः पवन प्रवर्तितं वर्णानाम् उच्चारणं भवति। अथैव वैखरी भवति हत इति नामधेया। मध्यमा पश्यन्त्योः अपरपर्यायः भवति अनाहतम्। इतः अग्रे श्वः विचारयिष्यामः। ओम नमो पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने
चिदानंद घनस्वात्म परमार्थ अववास। प्रणाम स्वामी जी। मेनते स्वामी जी आचार्य चिराग अप्रवृत्ति कपदा ओम नमो नारायण सविते पामी